अथ गीतामाहात्म्यम् भगवन् च भगवन्परमेशक्तिरव्यभिचारिणि प्रारब्धम् भुज्यमानस्य कथम् भवति हे प्रभो श्रीविष्णुर्वाच प्रारब्धम् भुज्यमानो हि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते महापापादिपानि गीताध्यानम् करोति चेत् क्वचित् स्पर्शन्न कुर्वन्ति नलिनीदलमम्बुवत् गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयः योगिनः पन्नगाश्च ये गोपाला गोपिकावापि नारदोद्धव पार्षदैः सहायो जायते शीघ्रम् यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि गीताश्रयेऽहम् तिष्ठामि गीता मे गृहं गीता गीताज्ञानमुपाश्रित्य त्रिल्लोकान् पालयाम्यहम् गीता मे विद्या, ब्रह्मरूपा न संशयः अर्थमात्राक्षरा नित्य स्वानिर्वाच्यपदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनम् वेदत्रयीपरानन्दा तत्त्वार्थज्ञानसंयुता योऽष्टादशम् नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति पाठे समर्थः सम्पूर्णे ततोऽर्थम् पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः त्रिभागं पठमानस्तु गङ्गास्नानफलम् लभेत् षडं शम् जपमानस्तु सोमयागफलम् लभेत् एकाध्यायन्तु यो नित्यम् पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्चिरम् अध्यायं श्लोकपादम् वा नित्यं यः पठते नरः स याति नरताम् यावत् मन्वन्तरं वसुन्धरे गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकम् तदर्थम् वा श्लोकानाम् यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतम् ध्रुवम् गीतापाठसमायुक्तः मृतो मानुषताम् व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमं गीतेत्युच्चारसंयुक्तः म्रियमाणो गतिम् लभेत् गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थं ध्यायते नित्यं। कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम् मलनिर्मोचनं पुंसाम् जलस्नानं दिने दिने सकृद्गीतां हसि स्नानं संसारमलनाशनं गीतामाश्रित्य बहवः भूभुजोजनकादयः निर्धूतकल्मषालोके गीतायाताः परं पदं ते शृण्वन्ति पठन्त्येव गीताशास्त्रमहर्निशम् न ते वै ज्ञेया देवा एव न संशयः ज्ञानाज्ञानकृतम् नित्यम् इन्द्रियैर्जनितम् च यत् तत्सर्वं नाशमायाति गीतापाठेन तत्क्षणम् स्य ज्ञानमाचारम् व्रतम् चेष्टां तपोयशः गीतार्थपठनम् नास्ति नाथमस्तत्परो जनः संसारसागरम् होरं तर्तुमिच्छति यो जनः गीतानावं समारुह्य पारं यातिसुखेन सह गीतायाः पठनम् कृत्वा माहात्म्यम् नैव यः पठेत् वृथा पाठो भवेत्तस्य श्रम एव ह्युदाहृतः एतन्माहात्म्यसंयुक्तम् गीताभ्यासम् करोति यः सतत्फलमवाप्नोति दुर्लभाम् गतिमाप्नुयात् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत् लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्